शिवां शिवालिविराजकन्या अम्बा भवानीं सौख्यहन्तरीं कुलेश्वरीं पाण्डवपूजितां तां श्रीयोगिनी पापहरां भजेयं श्रीयोगिनी पापहरां भजेयं नमो नमः। अजीतो अहं केन्द्रीयसंस्कृतविश्वविद्यालयस्य श्रीरघुनाथतीर्थपरिसरस्य ज्योतिषविभागस्य शास्त्रीप्रथमवर्षस्य छात्रोऽस्मि। इदानीम् अहं DSCC 5 इति अन्तर्गत जातिकरण विषये किञ्चित् वक्तुम् इच्छामि। यदि अहं जातिकरणम् इति वदन् तर्हि जातिकरणं कदा कर्तव्यं, कस्मिन् शुभकाले कर्तव्यम् इति प्रश्नं मनसि आगच्छति। जातिकरणम् इत्यर्थं नामकरणम् इति। नामकरणं कस्मिन् मुहूर्ते, कस्मिन् काले, कस्मिन् शुभकाले भविष्यति, कस्मिन् काले निषिद्धं भविष्यति इति विषये किञ्चित् वक्तुम् इच्छामि। तत्र जातिकरणं नाम अथ च नामकरणम् इति विषये मुहूर्तचिन्तामणिग्रन्थे रामदेवजी एकं श्लोकम् उक्तवान् तत्र यथा तज्जातिकर्मादिशिशोर्विधेयं परवाक्यविप्रोदितो शुभेहनि एकादशके द्वादशके अभिगस्त्रे मृदुध्रुवक्षिप्रचरो विषु स्यात् इति उक्तवान् रामदेवजी। तत्र यदि जातकस्य नामकरणं वयं करणीयं तदा किं तिथिषु वर्जनीयं तत्र उक्तमस्ति पर्वोरिक्तुं पर्वाख्यारिक्तुं तिथयो पर्वादितिथ्या इत्युक्ते अष्टमी तिथि, चतुर्दशी, पूर्णिमा, अमावास्या एतेषु तिथिषु नामकरणसंस्कार निषिद्धं वर्तते। तथा रिक्तातिथि, चतुर्दशी, नवमी तथा चतुर्दशी एतानि तिथिषु नामकरणम् इति निषिद्धं वर्तते। तथा यदि जन्मात् एकादश तथा द्वादश जन्मात् एकादश द्वादश के अभिगस्त्रे जन्म समयात् एकादश दिनी तथा च द्वादश दिनी यदि नामकरणं शुभं स्यात्। यदि कस्यापि जातकस्य जन्म अद्य भवति तर्हि अद्य एकादश दिनपर्यन्तः तस्य नामकरणम् इति शुभं जायते। यदि तत्र रिक्ततिथि आयाति तर्हि अशुभं भवति, तर्हि तस्मिन् अग्रे दिने इति ग्रहणीयं। तथा अत्र कस्मिन् नक्षत्रे तथा रिक्त तथा पर्वतिथिषु विहाय अन्यतिथिषु यथा प्रतिपदा, द्वितीया, तृतीया, पंचमी, षष्ठी, सप्तमी, दशमी तिथि तथा द्वादशी, त्रयोदशी एतेषु तिथिषु नामकरणः शुभं भवन्ति। अथ च ध्रुवसंज्ञकनक्षत्राणि ध्रुवसंज्ञकम् इति प्रश्नः याति। उत्तरात्रयोरोहिण्यो भास्करस्य ध्रुवं स्थिरम्। उत्तरा फाल्गुनी, उत्तराषाढा, उत्तरभाद्रपदा, रोहिणी नक्षत्र एतानि नक्षत्राणि ध्रुवसंज्ञकनक्षत्राणि भवन्ति। ध्रुवसंज्ञकनक्षत्रेषु अपि नामकरणं अथ च जातकरणं शुभं जायते। तथा मृदुसंज्ञक, मृगान्ते चित्ता, मित्रलक्ष्मी, मृदुमैत्रं, भिदुस्तथा एतानि नक्षत्रेषु नामकरणं जातकर्मः शुभं स्यात्। तथा मृदुध्रुव चरोरुषु स्यात्। क्षिप्रः चरोरुषु स्यात्। क्षिप्रसंज्ञकनक्षत्राणि हस्तः, पुष्यभिजित, क्षिप्रं लघुगुरुस्तथा हस्तनक्षत्र, पुष्यनक्षत्र, अभिजितनक्षत्र नक्षत्रेषु जातकर्मः शुभं स्यात् इति। तथा क्षेत्र चरोरुषु संज्ञकनक्षत्राणि स्वात्यादिदेशे स्त्रीणि चन्द्रश्चापि चरं स्वाति नक्षत्र
एतेषु नक्षत्रेषु जातकर्म श्लोक स्यात्। अत्र प्रश्नः आयाति जातं नामकरणः किमर्थं? किमर्थं नामकरणं? तत्र एकं श्लोकमस्ति, नामः किलस्य जगतः